सस्तभयम् प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलश सुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनततः सन्ततं सस्तभयम् प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलश सुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनततः सन्ततं सस्तभयम् प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु
शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघुसुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा वादेशक्तिप्रदात्री प्रणतजनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघुसुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्ध
चित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा वादेशक्तिप्रदात्री प्रणतजनततहे सन्ततं सस्तभयां प्रश्नानां दुस्तराणापि लघुसुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्ध्रभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा वादेशक्तिप्रदात्री प्रणतजनततहे सन्ततं सस्तभयां प्रश्नानां दुस्तराणापि लघुसुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्ध्रभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां
तरसा शृङ्गभूभ्रून्निवासा सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्दभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा जनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्दभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा जनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणां
सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृदाक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृदाक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा
चित्ता दिशती करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जनततहे सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशती करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा वादेशक्तिप्रदात्री प्रणतजनततहे सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशती करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां
मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा सन्ततं सस्तभयम् प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पंक्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा वादेशक्तिप्रदात्री प्रणतजनतः सन्ततं सस्तभयम् प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पंक्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा
सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनततः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा
भोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात् सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जनततहे सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात् सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा वादेशक्तिप्रदात्री प्रणतजनततहे सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात् सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा
शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा जनततहे सन्ततं सस्तभयां प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णं मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पंक्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा वादेशक्तिप्रदात्री प्रणतजनततहे सन्ततं सस्तभयां प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णं मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पंक्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रून्निवासा
सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनतः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा व्याख्यामृताक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्छितं मे वितरतु तरसा शृङ्गभूभृन्निवासा वादेशक्तिप्रदात्री प्रणतजनतः सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे
सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जाण्ड्यध्वान्तार्क पङ्क्तिस्तनुजितरजनीकान्तार्गर्वागमानां शीर्षैः संस्तूयमाना मुनिवरनिकरैः सन्ततं भक्तिनम्रैः करुण्यापारवारानिधिरगतनया सिन्धुकन्या विवद्या वाग्देवी वञ्चितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा जनततहे सन्ततं सस्तभयं प्रश्नानां दुस्तराणापि लघु सुसमाधानमाश्वेव वक्तुं वागीशाधैः सुराग्रयैर्विविध फलकृते सन्ततं पूज्यमाना वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा व्याख्यामृदाक्षमाला कलशसुलिखितैः राजन्धभोजपाणिः काव्यालङ्कारमुख्येष्वपि निशितधियं सर्वशास्त्रेषु तूर्णम् मुखेभ्योऽप्यार्धचित्ता दिशति करुणया या जवात्सा कृपाब्धिः वाग्देवी वाञ्छितं मे वितरतु तरसा शृङ्गभूभ्रूनिवासा